नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं नाट्यशास्त्रस्य प्रश्नोत्तरस्य षष्ठाध्यायस्य चतुर्थभागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। शृङ्गारात् कस्य रसस्य उत्पत्तिः जाता? हास्यरसस्य। रौद्ररसात् कस्य रसस्य उत्पत्तिः जाता? करुणरसस्य। वीररसात् कस्य रसस्य उत्पत्तिः जाता? अद्भुतरसस्य। बीभत्सरसात् कस्य रसस्य उत्पत्तिः जाता? भयानकरसस्य। यथा शृङ्गारात्तु भवेद्हास्यो रौद्रात्तु करुणो रसः विराच्चैवाद्भुतोत्पत्तिर्विभत्साश्च भयानकाः। शृङ्गारस्य अनुकृतिः का? हास्यः। हास्यरसः कस्य रसस्य अनुकृतिः भवति? शृङ्गाररसस्य। रौद्रस्य कर्म किं? करुणाः। करुणाः कस्य कर्म भवति? रौद्रस्य। वीररसस्य कर्म किं? अद्भुतम्। अद्भुताः कस्य कर्म भवति? वीररसस्य। बीभत्सस्य दर्शनं किं? भयानकाः। भयानकाः कस्य दर्शनं भवति? बीभत्सस्य। श्यामाः शब्दस्यार्थः कः? कृष्णवर्णाः। श्यामाः कस्य रसस्य वर्णाः भवति? शृङ्गाररसस्य। शृङ्गाररसस्य वर्णः कः? श्यामवर्णाः। हास्यरसस्य वर्णाः कीदृशाः? स्मिताः। श्वेतवर्णः कस्य रसस्य वर्णः भवति? हास्यरसस्य। कपोतवर्णाः कस्य रसस्य वर्णाः भवति? करुणरसस्य। करुणरसस्य वर्णाः कीदृशाः? कपोतवर्णाः। रौद्ररसस्य वर्णाः कीदृशाः भवति? रक्तवर्णाः। रक्तवर्णाः कस्य रसस्य वर्णः भवति? रौद्ररसस्य। वीररसस्य वर्णाः कः भवति? गौरवर्णाः। गौरवर्णाः कस्य रसस्य वर्णः भवति? वीररसस्य। भयानकरसस्य वर्णाः कीदृशा भवति? कृष्णवर्णाः। कस्य रसस्य वर्णाः कृष्णवर्णाः भवति? भयानकरसस्य। बीभत्सरसस्य वर्णाः कीदृशाः भवति? नीलवर्णाः। नीलवर्णाः कस्य रसस्य वर्णाः भवति? बीभत्सरसस्य। अद्भुतरसस्य वर्णाः कीदृशः भवति? पीतवर्णाः। पीतवर्णाः कस्य रसस्य वर्णाः भवति? अद्भुतरसस्य। अतः उच्यते श्यामो भवति शृङ्गारः स्मितो हास्यः प्रकीर्तितः कपोतः करुणश्चैव रक्तो रौद्र प्रकीर्तितः गौरो वीरस्तु विज्ञेयः कृष्णश्चैव भयानकः नीलवर्णस्तु विभत्सः पीतश्चैवाद्भुतः स्मृतः। शृङ्गाररसस्य अधिदेवता का? विष्णुः। विष्णुः कस्य रसस्य अधिदेवता भवति? शृङ्गाररसस्य। हास्यरसस्य अधिदेवता का? प्रमथः। प्रमथः कस्य रसस्य अधिदेवता भवति? हास्यरसस्य। रौद्ररसस्य अधिदेवता का? रुद्रः। रुद्रः कस्य रसस्य अधिदेवता भवति? रौद्ररसस्य। करुणरसस्य अधिदेवता का? यमः। यमः कस्य रसस्य अधिदेवता भवति? करुणरसस्य। बीभत्सरसस्य अधिदेवता का? महाकालः। महाकालः कस्य रसस्य अधिदेवता भवति? बीभत्सरसस्य। भयानकरसस्य अधिदेवता का? कालदेवः। कालदेवः
कस्य रसस्य अधिदेवता भवति भयानकरसस्य वीररसस्य अधिदेवता का महेन्द्रदेवाः महेन्द्रदेवाः कस्य रसस्य अधिदेवता भवति वीररसस्य अद्भुतरसस्य अधिदेवता का ब्रह्मदेवाः ब्रह्मदेवाः कस्य रसस्य अधिदेवता भवति अद्भुतरसस्य अतः उच्यते शृंगारो विष्णुदैवत्यो हास्य प्रमथदैवताः रौद्रो रुद्राधिदैवत्य करुणाः यमदैवताः बिभत्सस्य महाकालाः कालदेवो भयानकाः वीरो महेन्द्रदेवाः स्यादद्भूतो ब्रह्मदैवताः। अद्य एतावत्पर्यन्तं चतुर्थभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः पञ्चमभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।